ಶ್ರೀ ಗುರು ರಾಘವೇಂದ್ರಾಯ ನಮಃ ನಿತ್ಯಂ ಅಮ್ಮ ಮಗಳು ಯೂಟ್ಯೂಬ್ ಚಾನಲ್ಗೆ ಸ್ವಾಗತ ನನ್ನ ವಿಡಿಯೋ ನೋಡ್ತಿರುವಂತಹ ಪ್ರತಿಯೊಬ್ಬರಿಗೂ ನನ್ನ ನಮಸ್ಕಾರಗಳನ್ನ ತಿಳಿಸ್ತಾ ಇವತ್ತಿನ ಈ ವಿಡಿಯೋದಲ್ಲಿ ಗೀತಾ ಜಯಂತಿ ಪ್ರಯುಕ್ತ ನಾನು ಮತ್ತು ನನ್ನ ಮಗಳು ಇಬ್ಬರು ಭಗವದ್ಗೀತೆ ಹನ್ನೆರಡನೇ ಅಧ್ಯಯನ ಪಠನೆ ಮಾಡಿದ್ದೀವಿ ಆ ಕ್ಲಿಪ್ಪಿಂಗ್ಸ್ಗಳನ್ನ ಈ ವಿಡಿಯೋ ಮೂಲಕ ಅಪ್ಲೋಡ್ ಮಾಡ್ತಾ ಇದ್ದೀನಿ ಹಾಗೆ ಇವತ್ತು ಏಕಾದಶಿ ಆಚರಣೆ ಕೂಡ ಆಯಿತು ಮನೇಲಿ ರಾಯರಿಂದ ಆಶೀರ್ವಾದ ಕೂಡ ಪಡ್ಕೊಂಡೆ ಎರಡು ಬಾರಿ

श्रद्धया परयोपेताः ते मे युक्ततमामताः हेत्वक्षरमनिर्दश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलं ध्रुवं सन्नियम्यैन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतैते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्ता हि गतिर्दुःखं येतु ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहंसमुद्यर्थं मृत्युसंसारसागरात् भवामि न चिरत्पार्ता मय्या वेशितचेतसां मय्येव मन आदस्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत उर्ध्वं न संशयः शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मां तुं तु धनञ्जय अभ्यासस्य समर्तोऽसि मत्कर्म परमो भव मदर्ममपि कर्माणि कुर्वन् सिद्धि व्याप्ससि अतैत्य कर्तृमद्योगमाश्रितः सर्वकर्मफलत्यागम् ततः कुरु यथात्मवान् श्रेयो हि ज्ञानमभ्यास ज्ञानज्ञानं विशिष्यते ज्ञानकर्मफलत्यागम् इच्छान्तिरनन्तरम् अद्वेष्ट सर्वभूतानां मैत्रं करुण एव च निर्ममो निरहङ्कारः सर्वदुःखस् सुमी सन्तुष्टं सततं योगी यथात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मत्ता स मे प्रियः यस्मान्नो द्विजयते लोकाः लोकान्नो द्विजयते च यः हर्षामर्षभयोद्वेगैः अनपेक्षसुचि दक्ष उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो भक्ता स मे प्रियः यो न ऋष्यल्लिन द्वेष्टि न शोक्षति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् मे समे प्रियः समः शत्रौ चलमित्रे चोः चा, शीतोष्णसुखदुःखेषु समः विवर्जितः तुल्यनिन्दास्थितिर्मौनी सन्तुष्टयेन केनचित् अनिकेतः स्थिरमतिः भक्तिमान् मे प्रियो नरः एतु प्रियः ृतमिदं यतो श्रीभगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु